नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः अत्रे पुत्रदया पुरा त्वम् मनसूयां हि दत्ताभिधो जातशिष्यनिबन्धतन्दिदमना स्वस्थचरन्कान्तया दृष्टो भक्तदमेन तस्मै वरान् अष्टैशय्यमुखान् प्रदाय जिध सेनैव चान्देव सत्यम् कर्तृमथार्जुनस्य जरम् मात्रानदम् ब्रह्मद्वेषितदाखिलम् नृपकुलम् कन्दुञ्ज संजादो निदो भृगुकुले त्वम् रेणुगायाम् हरे रामो नाम पित्रो रधा सम्मदम् लभ्याम् न्यायगणचतुर्दशवया गन्धौ वराजे मन आसक्ताङ्गिलमादरम् प्रतिपिदु क्रोधाकुलस्याज्ञया दिगसोदरैः सममिमां चित्वाथ शान्दात्पिदु तेषाम् जीवनयोगमाभिधवरम् मादा जात्परान् पित्रा मातृमुदे स्तवाहृदवियल् धेनो मिजादाश्रमा प्रस्थायाधृगो लब्ध्वा तत्परशुम् तदुत्तदनुजच्छेदीमथातो मित्रमथाकृतम् प्राप्तो प्राप्यागमस्वाश्रमम् आखेडोपगतोऽर्जुन सुरगवी सम्प्राप्त संवल्गणैः त्वत्पित्रा परिपूजित पुरगतो दुर्मन्त्रिवाजा पुन ां क्रेतुं सजीवं न्ययुन्धबुधियातेनाविरुन्धन् शुक्रो जीविततादवाक्यजलितक्रोधोधसख्यासमम् बिभ्रध्यादमहोदरोपनिहितम् चापम् कुठारम् शरान् आरु साखवाह यंद्र गर्यधम